विंशति संवत्सरकालैः पूर्णवेदपुरी नाम्नी प्रकीर्त्य तृप्पूणित्तुरादेशायां नगरवासिनां क्षेमाय नगरसभा सामाजिकपदेन विराजित तोप्पिल्मठ श्रीरामस्वामी गोकुलाम्बा दम्पतीतनयः मान्यमहोदय श्रीरामस्वामी वेणुगोपालमहाशयाय अस्माकं प्रणामम्। सकुटुम्बस्य ते भवतः आयुरारोग्यसौख्यम् श्रीपूर्णत्रयीश पुरस्कृत्य प्रार्थयामि। इदं त्रिवेदपुरी लोकसमक्षं श्रीपूर्णत्रयी जयप्रकाशशर्मणेन समर्पिता 25 संवत्सरपूर्तिमहोत्सव शुभावसरमङ्गलपत्रिका। 25 संवत्सरपूर्ति महोत्सव शुभावसरमङ्गलपत्रिका। शुभावसर मङ्गलपत्रिका। ഈ സംസ്ഥയുടെ സാമാജിക പദത്തിൽ വിരാജിച്ച തോപ്പിൽ മഠം ശ്രീരാമസ്വാമിയുടെയും ശ്രീമതി ഗോകുലാമ്പാളുടെയും പുത്രനായ മാന്യശ്രീ ആർ വേണുഗോപാൽ മഹാശയന് പ്രണാമം. സകുടുംബത്തോടൊപ്പം അങ്ങയുടെ ആയുരാരോഗ്യ സൗഖ്യത്തിനായി ശ്രീ പൂർണ്ണത്രേശനോട് പ്രാർത്ഥിക്കുന്നു. ഈ പൂർണ്ണവേദപുരിയിലെ ജനസമക്ഷം ശ്രീ പൂർണ്ണത്രേശ ജയപ്രകാശ ശർമ്മയാൽ രചിക്കപ്പെട്ട രജത ജൂബിലി മഹോത്സവ ശുഭാവസര മംഗളപത്രിക.